मनस्स वर्जनः पवित्रेण Thank you.
सहस्रशीर्षा पुरुषः सहस्रखसहस्रपादे भूमिं विश्वतो वृत्वा यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषा नः यदन्नेनातिदोहति वानस्य महिमा जागश्च पुरुषः आरोस्य विश्वा भूतानि पादस्यामृतं दिवे पादोर्ध्वोदयेत् पुरुषः विश्वं व्यक्रामते नाशनानशने अभि आत् विराड जायता अधिपुरुषः जातो अत्यरिच्यता भूमिमथ पुरः पुरुषेण हमिषा यज्ञमदन्वता अस्यासीदाज्यम् स्यासन् परिधयः सप्तधमिध कृताः एवाय यज्ञन्तन्वानाः अभिघ्नन् पुरुषं भजन् यज्ञं बर्हिषि प्रोक्षन्ने पुरुषं जातमकृतः तेन देवा अयजन्ताश्च ये यज्ञात् सर्वहुतः सम्भृतं पृषदाज्य अशोकस्तागश्चक्रे वायव्याने अरण्यां ग्राम्याजये तस्माज्जज्ञात् सर्वहुतः सामानि जग्निरे छन्दागंसि जग्निरे तस्मात् यस्तस्मादजायत तस्मादस्वाजायन्ता भजाततः वोह जग्निरे तस्मात् जाता जहवजः पुरुषं यदधः पिधा व्यकल्पयन् किमस्य गौ बाहो गुरुपादावुच्यते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यः कृतः तदस्य यद्वै स्यः पद्भ्यागं जायत इन्द्रमा मनस जातः जायत आदिन्द्रश्चाग्निश्च जायत आसीदन्तरिक्ष भूमिर्दिशस्रोत्रात् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्दमधस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुजदास्ते माता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् वदधश्च दस्रः एवं विद्वानमृत इह भवति पन्थाजनाय विद्यते येन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमा हनाकं महिमानः सचन्ते यत्र पूर्वेदाः संभूतः पृथिव्यैरसा च विश्वकर्मणः समवर्ततादे यत्त्व
स्पष्टा विदधद्रूपमेति स्पृशत्य विश्वमजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्दमदः परस्तात् तमेवं विद्वानमृत इह भवति पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः जायमाना बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् परिधीनां वदमिच्छन्ति विभेदः यो देवेभ्य आतपति यो देवेभ्यो जातः ब्राह्मणेभ्यं ब्राह्मणं जनयन्तः देवाग्रेतदब्रवन्स्त्वैवं ब्राह्मणो विद्यात् देवाजनवदे श्च ते लक्ष्मीश्च पत्न्यौ नक्षत्राणि रूपाष्टं मनीषाणा सर्पं मनीषाणा विश्वन्नारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वनारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वस्यात्मे वरगं च पदगं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायण नारायण परज्योतिरात्मनारायण परः नारायण परं ब्रह्म तत्त्वं नारायणः परः जगं जगद्यस्मिन् दृश्यते तद्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्दमव्ययं कविगं समुद्रे विश्वजं भवकोशप्रतीकाशकं हृदयं चाप्यधो मुखम् हृदयं तद्विजानीयात् विश्वस्याय धनं महते तदगं शिरा विस्तुलं वत्याकोशजन्निभान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाग्निर्विश्वतामुखः ग्रभक् विभजन् तिष्ठन्नाहारमजरः कविः सन्तापयते स्वन्देहमापाददलमस्तकम् तस्य मध्ये वह्नि शिखा अनियोद्भाव्यवस्थितः रसोकवत्तन्विपीताभा स्यात्तनुपमा शिखाया मध्ये परमात्मास्थितः ब्रह्मा सशिवस्येन्द्रः साक्षरः परमस्वराट् सुदगं सत्यं वरं ब्रह्म पुरुष कृष्णपिङ्गलार्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः नारायणाय विद्महे
वासुदेवाय धीमहि नमो विष्णु प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि नमो विष्णु प्रचोदयात् नगमे ज्ञान प्रवजयप्पा जागंदेयस्कृतरगंधस्तं विचक्रमाणस्ते दुर्गाय विष्णुराटमसि विष्णु पृष्ठमसि विष्णुस्ते स विष्णुस्योरसि विष्णु ध्रुवमसि वैष्णवमसि विष्णवे त्वस्य प्रियमभिपाथस्य रो यत्र देवयवो मदन्ति क्रमस्य दगे बन्धुरित्था विष्णो पदे परमे मध्व उत्साह विष्णस्तव देवे ृगो न भीमः कुचर गिरिष्ठाः विक्रमणेक्षयन्ति भुवनानि विश्वा मात्रजातनुवावृधाना ते महि त्वमन्वश्नुवन्ति विद्मरजते पृथिव्या विष्णादेवत्वमस्य वित्से जग्रमे पृथिवे मे जयेता क्षेत्राय विष्णुर्मनुषेदसस्यन् ध्रुवस्य केन योजनतः रक्षितिकं सुजनिमाचकार देव पृथिवे मे जयेत क्रमे सतर्च संमहित्वाग्रह्यस्य स्थविरस्य नाम अतो देवा बन्धनाय विष्णुविदक्रमे पृथिव्या सप्तधामभिः विष्णुर्विजक्रमे मूढमस्य भागं सुरे वेणिपदा विजक्रमे विष्णु गोपाभ्यः धर्माणि धारयन् कर्माणि वद्यदयदानि वद्भजे इन्द्रस्य युज्यः सखा परमं वदन्ति सूरयः चक्षुरा तत विप्रादो विभन्यवाजाग्रभत्समिन्धने विष्णोर्यत्परमं पद हिरण्यवर्ण हरिणे सुवर्णरजधस्वन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः महावः जातवेदो लक्ष्मी मनभगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणः अस्वपूर्वमध्यक्तिनाय प्रबोधिनी पक्वये श्रीर्मादेवीर्जुषदान्यप्रयन्ति तर्पयन्ति स्थितां पद्मवर्णां स्वामिह पक्वये श्रियं चन्द्रां प्रभासन्दे प्रियं लोके देवगच्छामधारा
पत्मिनीमिं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिधातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु माजान्तराजाश्च वा या अलक्ष्मीः उपेतुमान् देवदघक्ते विद्यमनिना सह तदुद्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे श्रीमाजामलाञ्जे कामलक्ष्मी भूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् पुरादर्श नित्यवृक्षीश्वरेकं सर्वभूतानां तामिहोपक्वये श्रियं सत्यमधीमहे गुणां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्तव्येन प्रजाभूतामभिजगम्भवकर्तमायं वासय मे कुले मातरं पद्ममालिनी अवस्थिजन्तस्निग्धानि जिक्रेतवस मे गृहे देवीं मातरम् श्रियं वासय मे कुले सकरणे यस्किं पिङ्गलां पद्ममालिनीं हिरण्मयीं लक्ष्मीं जातवेदो मावह पुष्करिणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभोदङ्गावोदास्य स्वान् विन्देयं पुरुषाणः पद्मप्रज पद्मिनि पद्महस्ते पद्मालज पद्मदल विश्वप्रिये विष्णुमनोनुकूले पत्पादपद्मं मयि सन्निधत्स्व प्रियं वज जरेद्रभ्यादधाति प्रियं वसाना अमृतत्वमायन् भवन्ति सद्या समिधा ददहति तदमृचावषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्न लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्न लक्ष्मी भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा आयङ्गौ प्रश्निरक्रमेदसनन्मातरं पुनः व्यरञ्जप्रज
ृगम सद्धा विराजति वाक्पतंगाय शिश्रिये अस्य प्राणादपानत्यन्तश्चरति रोचना त्वा क्रुद्ध परो वपमन्युना यदवर्त्यल्पमग्नेः तत्तव पुनस्त दीपजामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसि द्वितीया विश्वे तद्देव पशवश्च दमाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्जद पितृणाजकर्मणः देवी हिरण्यगर्भिणी देवी प्रसोवरे द्रवती सावित्री हनो देवी मह्यगी महाधरणे महाद्यदिद्धद दुंगे दुंगे यज्ञे यज्ञे विभीषणे इंद्रपत्नी व्यापिनी सुरसित इहा वायुमते जलजजने त्रियंध राजादत्यंध परिमेदिनी परिधत्तंगाया पत्नी महेन्द्रदेवी माधवी माधव प्रिया लक्ष्मी प्रिया सखी देवी नमाम्यच्युत वल्लभाधराजे विद्महे तन्नो धरा प्रचोदयात् धनाजे विद्महे सर्वदिद्धे च धीमहि तन्नो धरा प्रचोदयात् विन्वन्ति स्रणामृतस्य गहपान्यामस्य उपसृणोमि वाचम् ेनागं हविषाय जामः विष्णुरगाय विचक्रमे दिवं पृथिवीमन्तरिक्षणे द्रवयुज्यमानाग श्लोकं यजमानाय कृण्वति तवति सवितराधिपत्यैः पयस्वतीरं तिराशानो अस्तु हस्वतिर्मातरिश्वतवायुः सन्धुवानावात अभिनो गृणन्तु विष्णुपत्नी मित्रः संवरुणः भवत्पर्यमान् इन्द्रो बृहस्पतिः विष्णुरक्रमः नमो ब्रह्मणे नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि तदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु भवतु मां तद्वक्तारम् शान्ति शान्ति शान्तिः मित्रस्य वरुणः नो भवत्वर्यमा इन्द्र बृहस्पतिः नो विष्णुरुरुक्रमः ब्रह्म
ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मादि त्वमेव प्रत्यक्षं ब्रह्मावादिश ऋतमवादिश सत्यमवादिश तन्मामवीत् तद्वक्तारमावीत् अवीन्म वक्तारम् ॐ शान्तिः सहनावतु सहनावनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचे जाचादिदाजानदिदातश्चि वाचे नमो नम वाचे नम वाचस्पदे नम ऋषि मन्द्रकृद्भ्य मन्द्रपदेभ्य मामृषज मन्द्र मन्द्रपदज परामृषे मन्द्रवृद मन्द्रपदे ्यादकम् दिवामदत्ता देवे शर्म मे शर्म पृथिवे शर्म विश्वमिद जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्य भुवनं वदिष्य वेदो वदिष्य यतो वदिष्य तप वदिष्य ब्रह्म वदिष्य सत्यं वदिष्य तस्मा अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजारे पजोन भोजादुपस्तरणमः प्रजारे पजोन भोजातं प्राणापानमुख्य मापातं प्राणापानो महादिष्टम् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमति देवे भवजमुद्यादकं दुःसोषे मनुष्येभ्यस्तं मा देवा बन्तु पितरणमदन्तु ॐ शान्ति शान्ति शान्तिः दच्छञ्जरावृणीमहे गातं यज्ञाय गातं यज्ञपदये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुजेभ्यः ऊर्ध्वं जिगातु भेषज सन्नास्तद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः नो वातः पवता मातरिश्वासन्नस्तपतु सूर्यः महानिशं भवन्तु न स्वगं प्रतिधेयता नोऽप्युच्छतु समादित्य उदेतु नः भवतु मृषेः व्योम सन्दृशे प्रतिष्ठासि प्रतिष्ठावन्तो भूयात् मम प्रतिष्ठायाच्छिस्मह्य प्रतिष्ठस्य भूयात् स्मात्
च वयं कृष्णः आवदवाहिवेदजं विवदवाहियत्नमः देवाना दुदयीयसे वामिमौ वातौ वात आसिन्धोरापरापदः दक्षं मे अन्य आवाधु परा वाधुयत्रवः वादते गृहे मृतस्य निधिर्हितः देहि देवते ततो न देहि भेदजम् ततो नो मह आवहवात आवातु भेषज ब्रह्मे मनोभूर्नाहृदे प्रणहायोगं चिदाविशते इन्द्रस्य गृहासितं त्वा प्रपद्ये सकस्ताश्वः जन्मे अस्तिदेन भो प्रपद्ये भुव प्रपद्ये दुव प्रपद्ये भो भवस्व प्रपद्ये वायं प्रपद्येनार्दाम् देवतां प्रपद्ये स्मानमाघनं प्रपद्ये प्रजापते ब्रह्मगोजं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं मौर्वन्तरं बृहदग्नज पर्वदा स्वस्ति मान्दजा स्वस्ति मानदाने प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहाशिष्टम् मयि मेधा मयि प्रजा मय्यग्निस्तेज दधातु मयि मेधा मयि प्रजा मयेन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सर्व भ्राज दधातो युधिरग्निभिः परिपादमस्म मरिष्टेभिरश्विना सुभगेभिः तन्नो मित्रो वरुणो मामहन्ता मदिति सिन्धु पृथिवी उतज्यौः गजानश्चित्र आभुवदुदि सदा वृध कया सचिष्ठया वृता सत्यमदाना मगं हिष्टमत्सदन्धतः दृढा चिदारुजे वसु अभिजनसखीनामभित चिरतृणा शतं भवास्योतिभिः मयस्य पन्नापदे दुरिन्द्र प्रियमे धारुजज माधमाना अपद्भान्तमोर्नु हि बुद्धिचक्षर्ममुग्ध्यस्मान् निधयेव बद्धाने न देवीरभिष्टज आप भवन्तु पीतजे संयोरभिस्रवन्तु नः ईशनवर्यण यजन्ति चर्जनेन अपोयाचामि भेषजम् मित्राणापवशदजस्सन्तु दुर्मित्रा तस्मै भोजाधर्यं च भज विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षते यो वः शिवतमोरसस्तस्य भाजयते हनः जतिरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपजनयथा जनः पृथिवी शान्ता साग्निना शान्ता सामे शान्ता
सुचगं समयतो अन्तरिक्षगं जान्तं तत्वहजुन च वन्दन् मे च तगं सुचगं समयतो योः शान्ता सादित्येन शान्ता सा मे शान्ता सुचगं समयतो दिवि शान्तिरन्तरिक्षगं च मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः हस्ते च रे चतुर्थे च तप मेध प्रतिष्ठा श्रद्धा सत्यं धर्म चेतानिम तिष्ठन्तमन तिष्ठन्तमागस्ते रे चतुर्थे च तप मेध प्रतिष्ठा श्रद्धा सत्यं धर्म चेतानि माम माजिषुः उदायुषा स्वायुष दोषधीनागं रसेनोत्पर्जन्यस्य सुष्मेणोदस्थाममृतागम् अनो चक्रदेवहितं पुरस्ता शुक्रमुच्चरते पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतकं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजिताम शरदः शतं च सूर्यं दृशे महद नव विभ्राजमानस्य हृदस्य मध्या समावृषभ स्वहिताक्षस्य विभस्य मनसा पुनात् ब्रह्मणश्च धन्यसि ब्रह्मण आनीस्थ ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा महि धारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीगं सदेवां यदहं वेद तदहं धारयानि मामद्वेदोऽधिविस्रसत् यानि सर्वमायुरजानि आभिर्गेर्भिर्यदतो नवो नमाप्यायय हरिवो वर्धमानः द्रव्यमहि गुजाति भुजिष्टभज अथ ते श्याम ब्रह्म प्रवादिष्मतन्नो महासीत् शान्ति शान्तिः Thank you.
नमो वेंकटेशाय।